तांस्ततापीडितान् दृष्ट्वा तदा लोकपितामहः उवाच श्लक्ष्णया वाचा सुखं सञ्जनयन्निव ब्रह्मोवाच किं करोमि सुराकामं दानवो वरदर्पितः स्त्रीवध्योऽसौ न पुंवध्यो विधेयं तत्र किं पुनः व्रजामोऽद्य सुरा सर्वे कैलासं पर्वतोत्तमं शङ्करं पुरतः कृत्वा सर्वकार्यविशारदम् ततो व्रजामवैकुण्ठं यत्र देवो जनार्दनः मिलित्वा देवकार्यं च विमृशामो विशेषतः इत्युक्त्वा हंसमारुह्य ब्रह्माकार्यसमुच्यते कार्यसमुच्चये देवांश पृष्ठतः कृत्वा कैलासाभिमुखो ययौ तावच्छिवोऽपि तरसा ज्ञात्वा ध्यानेन पद्मजम् आगच्छन्तं सुरैः सार्धं निर्गतस्वगृहात् बहिः दृष्ट्वा परस्परं तौ तु कृताभिवादनो वृषम् प्रणतौ च सुरैः सर्वैः सन्तुष्टौ सम्बभूवतुः आसनानि पृथक् तत्त्वा देवेभ्यो गिरिजापतिः उपाविष्टेषु तेष्वेव निशसादासने स्वके कृत्वा तु कुशलप्रश्नं ब्रह्माणं वृषभध्वजः पप्रच्छकारणं देवान् कैलासागमने विभुः शिव उवाच किमत्र गमनं ब्रह्मन् कृतं देवैः सवासवैः भवता च महाभाग ब्रूहि तत्कारणं किल ब्रह्म उवाच महिषेन सुरेशान् पीडिता स्वर्णिवासिनः भ्रमन्ति गिरिदुर्गेषु भयत्रस्ता सवासवाः यज्ञभुग्महिषो जातस्तथान्ये सुरशस्त्रवः सुरशत्रवः पीडितालोकपालाश्च त्वामद्य शरणं गताः मया ते भवनं शम्भो प्रापिता कार्यगौरवात् यद्युक्तं तद्विधस्वाद्य सुरकार्यं सुरेश्वर त्वयि भारोऽस्ति सर्वेषां देवानां भूतभावन व्यासोवाच इति तद्वचनं श्रुत्वा शङ्करप्रहसन्निव वचनं श्लक्षणया वाच प्रोवाच पद्मजं प्रति शिव उवाच भवतैव कृतं कार्यं वरदानात् पुरा विभो अनर्थदञ्च देवानां किं कर्तव्यमतः परम् ईदृशो बलवाच्चूरः ईदृशो बलवाञ्चूरः सर्वदेवभयप्रदः का समर्था वरा नारी तं हन्तुं मददर्पितं न मे भार्या न ते भार्या सङ्ग्रामं गन्तुमर्हति गत्वैव ते महाभागे युयुधा ते कथं पुनः निन्द्राणी च महाभागा न युद्धकुशलास्ति हि कान्या हन्तुं समर्थास्ति तं पापं मददर्पितं ममेदं मतमद्यैव गतवा देवं जनार्दनम्
स्तुत्वा तं देवकार्याय प्रेरयाम सुसत्वरम् सोतिबुद्धिमतां श्रेष्ठो विष्णु सर्वार्थसाधने मिलित्वा वासुदेवं वै कर्तव्यं कार्यचिन्तनं प्रपञ्चेन च बुद्ध्या स संविधास्यति साधनं व्यसुवच इति रुद्रवच श्रुत्वा ब्रह्माद्यासुरसत्तमाः उत्थितास्ते ततेत्युक्त्वा शिवेन सह सत्वराः स्वकीयैर्वाहनैः सर्वे युयोर्विष्णुपुरं प्रति मुदिता शकुनान् दृष्ट्वा कार्यसिद्धिकरान् शुभाङ्करान् शुभान् वभूर्वाथा शुभाशान्ताः सुगन्धाशुभसंस्थिनः पक्षिणश्च शिवावाच तत्रोचोपति सर्वशः निर्मलं चाभवद्योम दिशश्च विमलास्तथा गमने तत्र देवानां सर्वं शुभमिवाभवत् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे पराजितदेवतानां शङ्करशरणगमनवर्णनं नाम सप्तमोऽध्यायः।